अस्मिन् गोपतौ स्यात् बह्वीर्यजमानस्य पशून्पाहि नड्वानासो सप्तिः पुरान्तिर्जोगा जिष्णुरदेष्टाः सभेयो जुवास्य जजमानस्य वीरो जायतान्निकामे निकामेनः पर्जन्यो परेगतो बलवत्यो न ओगदयः पच्यन्ताञ्जोगक्षेमो नः कल्पताम् रराटमदिभिन्नोः न प्रेष्टो भिन्नोः स्योरदिर्भिन्नोर्ध्रुवोदि वैष्णवमदिभिन्नवेत्वा भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च भूलहोय कर्ममा अबोधे माफ करी देजे जो होया भूल कर्म बाड़ी ने भस्म योगिनम व्यातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तुलम्बोदराय एकदन्ताय विघ्नाधिने शिवसुताय श्रीवरदमूर्तये नमः अमृताभिषेको दुर्गा क्षमा शिवा दात्री स्वाहा नमोऽस्तुते वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमा